महादेव शम्भो। ॐ शता चक्षुरुता शतो मुखो शतो बाहुरुता विशुता सम्बाहुभ्यां धमति सपत्नीका भूमि जलयन्नने एकः। ॐ शता चक्षुरुता शतो मुखो शतो बाहुरुता विशुता सम्बाहुभ्यां। ॐ ध्यानं कुर्यात्। चन्दन परिमले अभ्यर्थिता सागरात् सम्यक् न्यासे समस्तबुधनिभिः शोभाव्य शोभाव्रते श्रीमुदे दुर्गे प्रसीद दुःखापहे पाहि मां गेहमनाकृते गर्वितं प्रणमति श्रीसङ्गमो मोक्षति देशे मित्रतिपाक्तकं सुकृतिति क्षमावल्लभो मृत्युर्वैदति दूषणं गुणोति वेद्वाद संसेवनात् तां वन्दे भवीतिभञ्जनकरी गौरी गिरीश प्रियां सुरासुरेन्द्रादिकिरीटिमौक्तिकैर्युक्तं सदा यत्पादपङ्कजं परावरपातु सुमङ्गलं नमामि भक्त्या तव स्तनभरणमृतां शुभ्रवस्त्रोत्रियां या लक्ष्मी दिव्यरूपे मणिगणगिरिदेशनापिदा हेमकुम्भै सा नित्या पद्महस्तां मम वस्तु गृहे सर्वमङ्गल्ययुक्तां पुत्रान् देहि धनं देहि सौभाग्यं देहि मङ्गले अन्या च सर्वकामा च देहि देवी नमस्तुते। आवाहनं न जानामि न जानामि तवार्चनं पूजां चैव न जानामि क्षम्यतां परमेश्वरे। ॐ ज्ञानेनाय शमयन्त जीवास्तानि धर्माणि पथमानासन्नः तेहनामं महिमानः शचन्दाय प्रभुर्वे साध्याः सन्ति देवः। नानासुगन्धिपुष्पाणि यथा करोद्भवानि च पूर्णा परमेश्वरी। ॐ सर्वरूपा मयि देवी सर्वं देवीं मयं जगत्त्वं विश्वरूपां त्वां नमामि परमेश्वरी। बोलिए जगदम्बा मैया की जय हो, ईश्वर महादेव की जय हो, विजयेश्वर महाराज की जय हो, गौरी माता की जय हो, जय माता की जय हो, चाड़ माता की जय हो, खेड़ माता की जय हो, वासुदेव नारायण महाराज की जय हो, महाराज की जय हो, गुरु महाराज की जय हो, सनातन धर्म की जय हो, पवन पुत्र हनुमान की जय हो। ओम नमः पार्वती पते हर हर महादेव शंभो। स्वस्ति प्रजाभ्यः परिपालयन्ता न्यायेन मार्गेण मही महिषा गोब्राह्मणेभ्यः शुभमास्तु नित्यं लोकाः समस्ता सुखिनः भवन्तु, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। अशोको। ओम रक्ष रक्षा महादेवी रक्ष रक्ष भक्तानां भवंत्रता त्राता भव वरद बृहस्पति प्लावती भवेत् जन्मनि जन्मनि। विशेष दक्षिणा पुनः फलहितवे दक्षिणा काञ्चनी देवी स्थापयामि तवाग्रतः। ॐ मन्त्रार्थः शत्रूणां निराकर्तुः मित्राणां त्वचामारमय्यते धनं धान्यं पशुलाभं च संवत्सरं दीर्घमायुः। ॐ जगदम्बा भैरवाय नमः। ॐ महाकायं सर्वाङ्गं महारूपं भैरवाय ॐ समर्पयामि महाभैरवाय नमः। समर्पयामि अक्षतान् समर्पयामि पुष्पाणि समर्पयामि। निवेदयामि। ॐ प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, समानाय स्वाहा, समानाय स्वाहा। जय माते गुरे नमः। ओम वाद्यं समर्पयामि जय माते गुरे नमः। ओम गन्धं समर्पयामि जय माते गुरे नमः। अक्षतान् समर्पयामि, पुष्पाणि समर्पयामि, धूपं समर्पयामि, ओम प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, समानाय स्वाहा। समर्पयामि। उच्चाटमादेश्वरी नमः। पाद्यं समर्पयामि, गन्धं समर्पयामि, अमृतं समर्पयामि, पुष्पाणि समर्पयामि, धूपं समर्पयामि, दीपं दर्शयामि, नैवेद्यं निवेदयामि। ओम प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। ॐ वन्दे देवम् उमापतिं स्वरूपं, वन्दे जगत्कारणं, वन्दे पन्नगभूषणं प्रियधरं, वन्दे पशूनां पतिं, वन्दे सूर्यशशाङ्कवन्दिनयनं, वन्दे मुकुन्दं प्रियं, वन्दे भक्तजनाजिरञ्जवर्णं, वन्दे शिवं शङ्करम्। संकल्पं कुर्यातः। ॐ आदित्यादिदेशकालो संकीर्त्यः मम यजमानः श्रीमान हिरेन्द्र सिंह जी शर्मणः अत्र देवी बहन माता मंदिरे प्रथम दिन आरभ्य अद्य षष्ठ दिन संबंधित सांब सदा शिव पूजन अर्चनम शिव देवता पूजन अर्चनम अहं करिष्ये मया करिष्ये पाद्यादि पूजेता। ओम सहस्राय मिडुबे। ओम ओम नमः सुनीलदेवाय प्रातः भगवो वपः। ओम आचमनीयम्। ओम त्र्यंबकं यजामहे।